भूमाधिकरणे पूर्वपक्षः निरूपणीयः अस्ति। तत्र प्राण एव भूमपदार्थः इति पूर्वपक्षी मन्यते। तर्हि सिद्धान्तिनां पक्षतः प्रश्नो भवति, कथं प्राणे भूमनि व्याख्यायमाने यत्र नान्यत् पश्यति इत्येतद् भूम्नो लक्षणपरं वचनं व्याख्यायेत इति। तत्र भूम्नः लक्षणमुक्तम्। इदानीं भूमा नाम शब्दस्य अर्थः कः यः कोऽपि भवतु, शब्दस्य प्रवृत्तिनिमित्तं किम् इति बाहुल्यम् इति विचारितं, तदादाय निर्णयः कर्तुं न शक्यते, नापेक्षते च। यतः लक्षणं श्रुत्या एव साक्षात् उक्तमस्ति, यत्र नान्यत् पश्यति नान्यत् शृणोति नान्यत् विजानाति स भूमा इत्युक्तमस्ति। व्युत्पत्तिनिमित्तम् इति वक्तव्यं। व्युत्पत्तिनिमित्तं नाम पदस्य व्युत्पत्तिः, यम् अर्थमादाय पदस्य व्युत्पत्तिर्जाता सा व्युत्पत्तिनिमित्तम् इति उच्यते। तदेव सर्वत्र प्रवृत्तिनिमित्तं भवति इति नास्ति, कदाचित् भवेत् कदाचित् न भवेत्। इदानीं गोशब्दः वर्तते, गोशब्दस्य गच्छति इति गौः इति व्युत्पत्तिनिमित्तं, परन्तु प्रवृत्तिनिमित्तं तु गोत्वमेव। अन्यथा तिष्ठन्त्यां गवि प्रयोगो न स्यात्, गच्छत्सु अन्येषु गोशब्दप्रयोगश्च स्यात्। अतः गच्छति इति दृष्ट्वा, गच्छति वा न वा इति दृष्ट्वा गौः इति पदं न प्रयुज्यते, किन्तु गोत्वमस्ति वा इति दृष्ट्वा पदं प्रयुज्यते। अतः गोत्वं प्रवृत्तिनिमित्तं शक्यतावच्छेदकम् इति वदामः। अत्र तु वस्तुगत्या बाहुल्यम् उच्यते, शक्त्या धातुना नाम व्युत्पत्तिलभ्यः अर्थः बाहुल्यम् इति भवति। तच्च इदानीं लक्षणानुसारेण अपरिच्छिन्नत्वे पर्यवस्यति इति सिद्धान्ती न वक्तव्यमस्ति अन्ते। अपरिच्छिन्नत्वम् इत्यर्थे इदं पर्यवस्यति, तर्हि तत् स्वीकर्तुं शक्यते। तत्सर्वमस्तु, आदौ श्रुत्या एव साक्षात् दत्तं लक्षणं योजनीयं भवता। यत्र नान्यत् पश्यति नान्यत् शृणोति नान्यत् विजानाति स भूमा इति भूम्नः लक्षणम् उक्त्वा तस्य व्यावर्त्यं च उक्तं। यत्र अन्यत् पश्यति अन्यत् शृणोति अन्यत् विजानाति तदेतत् न भवति, तदल्पं, तत् अपरिच्छिन्नं न भवति इति च उच्यते। एवं स्थिते कथं भवता प्राणो भूमा इति कथम् उच्यते इति पूर्वपक्षी प्रष्टव्यः। तर्हि अयं लक्षणपरः अयं वाक्यशेषः कथं योजनीयः त्वया इति चेत् सः वदति, उच्यते सुषुप्त्यवस्थायां प्राणग्रस्तेषु करणेषु। पश्यतु किं करोति सः, सुषुप्त्यवस्थां प्रति नीत्वा लक्षणं योजयति। पूर्वपक्षिणाम् आशयः प्राणो भूमा इत्युक्ते कथं प्राणो भूमा एवं लक्ष्यते इत्युक्ते तस्य स्वभावविशेषः सुषुप्त्यवस्थायां ज्ञायते। तदादाय श्रुतिः लक्षणं वदति इति। सुषुप्त्यवस्थायां प्राणः वर्तते, अन्यत् किमपि नास्ति, लोकप्रसिद्धं प्राणसञ्चारस्तु अस्ति। यत्र नान्यत् पश्यति नान्यत् शृणोति नान्यत् विजानाति, सुषुप्त्यवस्थायां प्राणस्तु वर्तते। तर्हि यस्याम् अवस्थायां विषयान्तरज्ञानं नास्ति तस्यामप्यवस्थायाम् अयं प्रवर्तमानो वर्तते। यस्मिन् काले इत्येव अस्तु, एवं यस्मिन् काले नान्यत् पश्यति नान्यत् शृणोति नान्यत् विजानाति, कुतः सुप्तः। यस्मिन् काले इति मास्तु, यत्र यत्र न तदेव तदेव। अतः यत्र इत्युक्ते यस्मिन् भूम्नि, अत्रापि तथैव
स भूमा इत्युक्ते सः प्राणः इति अर्थो वक्तव्यः पूर्वपक्षिणः। भूमा नाम प्राणः अस्य मते। तर्हि यत्र प्राणे एतत् किञ्चित् योजनीयं। प्राणमात्रे प्रवर्तमाने प्राणे सञ्चरति सुषुप्त्यवस्थायां। सुषुप्त्यवस्था इति अत्र वाक्ये नास्ति, अस्माभिरेव स्वयं तद् ऊहनीयम् इति पूर्वपक्षिणाम् आशयः। यत्र इत्यनेन प्राण एव गृह्यतां, भूमा एव गृह्यतां। यत्र इत्युक्ते भूम्नि इत्युक्ते पूर्वपक्षिणां रीत्या प्राणे सञ्चरति सति अन्यत् न पश्यति, अन्यत् न विशृणोति इत्युक्ते सुषुप्त्यवस्थां गत्वा पश्य, सुषुप्त्यवस्थां पर्यालोचय, तर्हि अस्य अभिप्रायः लब्धुं शक्यते इति वदति। पश्यतु, कालीनप्राणे समन्वयो भवति। नाम तत्र तदा एव तस्य विशेषः लभ्यते। किं सुषुप्त्यवस्थां नीत्वा भवता लक्षणम् उच्यते वा इत्युक्ते सत्यं। यदा तस्य विशेषः ज्ञायते ताम् अवस्थां नीत्वा खलु लक्षणं वदामः। अन्यथा नैयायिकैः ज्ञानाधिकरणत्वम् आत्मनः लक्षणम् उक्तं, सुषुप्त्यवस्थायां नास्ति खलु इति पृष्टे। सुषुप्त्यवस्थायां ज्ञानाधिकरणत्वं मास्तु, जाग्रदवस्थायाम् आत्मनः विशेषः कः? ज्ञानाधिकरणत्वम् अस्ति। जाग्रदवस्थायां स्वप्नावस्थायां च आत्मा ज्ञानाधिकरणं भवति। अयमेव आत्मनः विशेषः। सः विशेषः सुषुप्त्यवस्थायां न लभ्यते, मास्तु। जाग्रति स्वप्ने च अयं विशेषः अस्ति खलु, सुषुप्त्यवस्थायां नास्ति इत्युक्ते मास्तु, जातिघटितलक्षणं स्वरूपयोग्यत्वं किमपि कर्तव्यं। तद्वत् प्राणस्य कः विशेषः इत्युक्ते सुषुप्त्यवस्थायामेव तस्य विशेषः। कुतः? अन्यविषयकविज्ञानरहितकालेपि अयं प्रवर्तमानो वर्तते इति अभिप्रायः। इति यच्छब्दस्य सुषुप् तद् किमर्थं तथा अपेक्षा नास्ति किल? यत्र इत्युक्ते काल एव वक्तव्यः इति नास्ति। तत् इदानीम् अन्यत्र इत्यादि शब्दाः अन्यत्र धर्मात्, अन्यत्र अधर्मात्, अन्यस्मिन्, अन्यत् इत्यर्थे अन्यत्र इति प्रयुक्तं। तादृशप्रयोगाः वर्तन्ते तावदेव। अधिकरणत्वमपि वक्तुं शक्यते। यस्मिन् भूम्नि अधिकरणत्वं वा किञ्चित् विषयसप्तमी वा? यस्मिन् भूम्नि विषयसप्तमी न पश्यामः। सुषुप्त्यवस्थायां प्राणग्रस्तेषु करणेषु दर्शनादिव्यवहार निवृत्तिदर्शनात् सति सप्तमी भवतु। सति सप्तमी कुतः? यस्मिन् प्राणे सति, यस्मिन् प्राणे सति, प्राणे सति इत्यर्थः। प्राणे विद्यमाने सति सुषुप्त्यवस्थायामेव अयं विशेषः उपलभ्यते तावदेव। प्राणो विद्यते। सुषुप्त्यवस्थायां प्राणग्रस्तेषु करणेषु, प्राणेन ग्रस्तानि करणानि तदा इन्द्रियादीनि इति कृत्वा कार्यकार्याणि न भवन्ति। प्राणग्रस्तेषु करणेषु दर्शनादिव्यवहारनिवृत्तिदर्शनात्, दर्शनादिव्यवहारनिवृत्तिः दृश्यते। दर्शनात् सम्भवति प्राणस्यापि यत्र नान्यत् पश्यति इत्येतल्लक्षणं। तथा च श्रुतिः न शृणोति न पश्यति इत्यादिना सर्वकरणव्यापारग्रस्तं व्यापारप्रत्यस्तमयरूपां सुषुप्त्यवस्थाम् उक्त्वा प्राणाग्नयः एव एतस्मिन् पुरे जाग्रति इति वर्तते। प्राणाग्नयः, प्राणाग्नयः इत्युक्ते प्राणरूपाः अग्नयः, तत्र कल्पनया उच्यते। तत्र तस्याम् एव अवस्थायां पञ्चवृत्तेः प्राणस्य जागरणं ब्रुवति, प्राणप्रधानां सुषुप्त्यवस्थां दर्शयति। सुषुप्त्यवस्था प्राणप्रधाना, कुतः? प्राणाः जाग्रति सुषुप्त्यवस्थायाम्, अन्यत् सर्वं सुप्तम् इति एवं दर्शयति। यच्च एतद् भूम्नः एवञ्च इदं जातं पश्यतु, यत्र नान्यत् पश्यति इति योजितम्। अनन्तरं किमस्ति? भूमा वै सुखम् इत्यस्ति।
यो वै भूमा तत् सुखम् इत्यस्ति तदपि उपपद्यते पश्यन्तु यच्चैतत् भूम्नः सुखत्वं श्रुतं यो वै भूमा तत् सुखम् इति तदपि अविरुद्धं कुतः यत्रैष देवः स्वप्नान् न पश्यति अथ यदेतस्मिन् शरीरे सुखं भवति इति सुषुप्त्यवस्थायामेव सुखश्रवणात् केवलं सुखमात्रावस्था सुषुप्त्यवस्था अतः प्राणे योजयितुं शक्यते यच्च यो वै भूमा तद् अमृतम् इति तत्र किं क्रियते यो वै भूमा तद् अमृतम् इत्यस्ति अमृतत्वम् एतत् प्राणे सङ्गच्छते वा इति क्लेशः तदपि प्राणस्य अविरुद्धं कुतः प्राणो वा अमृतम् इति श्रुतेः एका श्रुतिरस्ति तावदेव प्राणो वा अमृतम् इति तत्र स्तुतिरूपेण वा स्वीक्रियताम् वा इति वैकल्पिकं नास्ति प्राणो वा अमृतम् इत्यस्ति तद् वै इत्यर्थे प्रयोगः प्रसिद्धिं सूचयितुं श्रुतौ बहुत्र तथा प्रयोगः विकल्पं बोधयितुं न कथं पुनः प्राणं भूमानं मन्यमानस्य तरति शोकमात्मवित् इत्यात्मविविधिषया प्रकरणस्य उत्थानम् उपपद्यते अयं प्रश्नः इदानीं भूमा इत्यनेन भूमशब्दार्थः प्राण एव इति भवता उच्यते चेत् प्रकरणस्य उपक्रमः न सङ्गच्छते खलु प्रकरणस्य कथां स्मरतु प्रकरणस्य उपक्रमे कथमासीत् नारदः आगतः त्वया किं पठितमिति पृष्टं जगतीतले या विद्याः वर्तन्ते सा सर्वापि मया पठिता तथापि अहं शोकनिवृत्तिं न प्राप्तवान् तर्हि शोकनिवृत्त्यर्थं यत् ज्ञातव्यं तदुपदिश इति आरब्धं तर्हि तत्खलु इदानीम् उपदेष्टव्यं प्राणम् उपदिश्य उपसंहारः जातः इत्युक्ते उपक्रमेण ऐक्यं न भवति अयं क्लेशः तर्हि तत् पृच्छति कथं पुनः प्राणं भूमानं मन्यमानस्य तरति शोकमात्मवित् इत्यात्मविविधिषया तरति शोकम् आत्मवित् अहं शोचामि श्रुतं ह्येव मे भगवद्दृशेभ्यः भवादृशानां मुखात् मया श्रुतम् आत्मवित् शोकं तरति अहम् आत्मवित् नास्मि अन्यत् बहु जानामि परन्तु आत्मवित् नास्मि अतः शोकम् अनुभवामि आत्मानम् उपदिश इति खलु आगतवान् सः इदानीं प्राणम् उपदिश्य उपसंहारो जातः इत्युक्ते तत् प्रकरणानुगुण्यं नास्ति इति तत्र कथम् उपपद्यते प्रकरणस्य उत्थानं कथम् उपपद्यते प्राण एव इह आत्मा विवक्षितः इति ब्रूमः तत्र सिद्धान्तिनां समाधानम् इह प्राण एव आत्मा विवक्षितः इत्युक्ते अनेन नारदेन पृष्टः आत्मा अत्र प्राण एव इति वक्तव्यम् उपसंहारे प्राण एव वर्तते चेत् पृष्टः अपि स एव उत्तरानुसारेण प्रश्नस्य अभिप्रायः इदानीं योजनीयः तर्हि प्राण एव नारदेन पृष्टः आत्मा इति स्वीक्रियताम् इति कथम् एवं स्वीकर्तुं शक्यते इत्युच्यते चेत् उच्यते तथा हि प्राणो पिता प्राणो माता प्राणो भ्राता प्राणस्वसा प्राणः आचार्यः प्राणो ब्राह्मणः इति अग्रे प्राणविद्यायां वाक्यशेषः अयम् अत्रैव इत्येवं प्राणमेव सर्वात्मानं करोति प्राणो पिता प्राणो माता प्राणो भ्राता इत्युक्ते ये आत्मानः लोके प्रसिद्धाः तेषाम् उपलक्षणं खलु इदं बहून् श्रावयति अन्यत् भवता एव स्वीकर्तव्यं ये आत्मानः भवन्ति जीवात्मानः ते सर्वेपि प्राण एव इति तत्रैव श्रुत्या उक्तं तर्हि अयमेव आशयः अवगन्तव्यः इति प्राणमेव सर्वात्मानं करोति सर्वस्य यः आत्मा सः प्राण एव इति वदति लोकेपि प्राणः गतश्चेत् आत्मा गतः इति लोके व्यवहारः अस्ति अतः प्राण एव आत्मा अत्र भूमा नारदेन पृष्टः आत्मा अपि प्राण एव यथा वा अरा नाभौ समर्पिताः एवम् अस्मिन् प्राणे सर्वं समर्पितम् इति च सर्वात्मत्व अरनाभि निदर्शनाभ्यां च संभवति वैपुल्यात्मिका भूमरूपता प्राणस्य वैपुल्यं खलु भूमा इत्युक्ते वैपुल्यं बाहुल्यम् इत्यादि अर्थः
शब्दाद् लब्धः एवं वैपुल्यरूपता भूमरूपता च प्राणस्य सङ्गच्छते वा इत्युक्ते सङ्गच्छते इति तत् कथं यथा वा अराः नाभौ अर्पिताः समर्पिताः एवम् अस्मिन् प्राणे सर्वं समर्पितं सर्वं प्राणे समर्पितम् इत्यादि श्रुतिबलात् इदम् अयं विपुलपदार्थः इति लभ्यते तस्मात् प्राणो भूमा इत्येवं प्राप्तम् इति प्राप्ते समाधानम् उच्यते इति एवं प्राणस्य उपदेशेन शोकतरणं लोके इदानीं लौकिकरीत्या पश्यामश्चेत् सुषुप्तिकाले शोकतरणमस्ति परन्तु अनेन किम् उपदिष्टं स्यात् अयं प्राणः लोकरीत्या चेत् किं भवति सुषुप्तिकाले शोकतरणं वर्तते तर्हि सुषुप्तिं प्राप्नोतु इति उपदेशो वा सुप्तो भव सर्वदा एवं मास्तु तस्य लोके एव सुखरूपता वर्तते सुषुप्तिकाले सः अनुभूयते सुखात्मकः अनुभूयते प्राणः अन्यत् किमपि नास्ति अतः तस्य उपासनं कृत्वा तेन अदृष्टविशेषद्वारा किञ्चित् शोकतरणं भवति तद् आत्यन्तिकं न स्यात् आत्यन्तिकमिति न अभिप्रायः आत्यन्तिकमोक्षः न पृष्टः बहु जानाति बहु व्यापारवान् अत्यन्तं क्लेशम् अनुभवति तत्र मम दुःखस्य समाप्तिरेव नास्ति इत्युच्यते सामान्य उपदेशः क्रियते किञ्चित् सुप्त्वा श्रान्तिं कुरु लौकिकोपदेशः तावन्मात्रेण समापनीयमिति नास्ति प्राणोपासनं विवक्षितं तस्य लोके एव प्राणसञ्चारावस्थायां केवलप्राणसञ्चारमात्रावस्थायां सुखम् अनुभूयते इत्युक्त्वा तत्र अन्यत् सर्वम् आत्यन्तिकसुखं दुःखनिवृत्तिः यद्यपि नास्ति तथापि तात्कालिकदुःखनिवृत्तिः लोके एव दृश्यते इति प्रदर्श्य प्राणोपासनं सङ्कीर्त्य तस्य तत्र प्रेरयति इत्येवं तावन्मात्रेण इदं प्रकरणं तिष्ठति इति योजनीयम् इतोपि विशिष्य योजनाः पूर्वपक्षिणां बल आधानाय कथं योजनं कर्तव्यम् एतत् सर्वं व्याख्यानेषु वर्तते तदिदानीं प्राणविदो इत्यर्थः प्राणोपासकः तथैव खलु उक्तम् इदानीम् आत्मशब्दस्य प्राणः इति अर्थो ग्राह्यः उपसंहार अनुसारेण प्राणे उपसंहारः प्रकरणस्य भूमा इत्यपि प्राण एव उच्यते एवं योजितं पूर्वपक्षिणा अग्रे तु व्याख्याने पश्यन्तु तत् सत्यं प्राणोपासनमेव अत्र कर्तव्यत्वेन अन्ततो गत्वा मुख्यः अयम् उपदेशः प्राणविषयकः प्राणोपासनविधिरेव अत्र अस्मिन् प्रकरणे मुख्या इति जातम् एवं प्राप्ते इदमुच्यते परमात्मैव इह भूमा भवितुमर्हति न प्राणः कस्मात् सम्प्रसादाद् अध्युपदेशात् सूत्रं विचित्रमस्ति पश्यतु भूमा सम्प्रसादात् अध्युपदेशात् सम्प्रसादात् पञ्चमी अधि उपदेशः सम्प्रसादात् इत्यत्र सम्प्रसादशब्देन सम्प्रसाद इति सुषुप्तं स्थानमुच्यते इति सम्प्रसादः इति शब्देन सुषुप्तिः उच्यते सुषुप्तं स्थानं तत्र बृहदारण्यके इदं पदं वर्तते सुषुप्त्यवस्थां पुरस्कृत्य सम्प्रसादः इति सम्यक् प्रसीदति अस्यां सुषुप्तौ अथवा अस्मिन् इति सम्प्रसादः प्रसीदति सुखमनुभवति सम्यक् सुखमनुभवति इत्युक्ते दुःखसंस्पर्शरहितं सुखं तात्कालिकं वा अनुभवति इति सुषुप्त्यवस्था सम्प्रसादशब्देन उच्यते अत्र तु वस्तुगत्या किम् अपेक्षते सुषुप्त्यवस्था इति न सुषुप्त्यवस्थागतः प्राणः विवक्षितः अस्ति सम्प्रसादशब्देन साक्षात् सम्प्रसादशब्देन सुषुप्त्यवस्था उच्यते
अत्र तु सम्प्रसादशब्देन सुषुप्त्यवस्थागतः प्राणः इदमपि बृहदारण्यके सुषुप्त्यवस्थां प्रदर्श्य तत्र प्राणसञ्चारम् उक्त्वा सर्वं तत्र वर्तते। अत्र किमर्थम् अयं शब्दः प्रयुज्यते इत्युक्ते प्राणः इत्येव प्रयोक्तुं शक्यते खलु। तस्मिन् प्रयोक्तव्ये प्राणादध्युपदेशात् इति वक्तव्ये सम्प्रसादादध्युपदेशात् सूत्रकारः किमर्थं प्रयुङ्क्ते इत्युक्ते अत्र पूर्वपक्षस्य युक्तिं सूचयितुं। वस्तुगत्या अत्र सिद्धान्तिनाम् अपेक्षितः सूत्रार्थकः अत्र प्राणविद्याम् उपदिश्य उपदेशः न परिसमाप्यते अनेन। किं तर्हि तदुपरि परमात्मनः उपदेशः अस्ति। प्राणविद्या उपदिष्टा, प्राणोपासनम् उपदिष्टं नास्ति इति न, परन्तु तदनन्तरं प्राणविद्याम् उपदिश्य तदुपरि अग्रे गत्वा परमात्मनः उपदेशो वर्तते। स एव उपदेशः अत्र भूमा इति यत्र नान्यत् पश्यति इत्यनेन ग्राह्यः इति विवक्षा वर्तते। तर्हि प्राणात् अधि उपरि उपदिश्यमानः सोऽपि प्राणो न भवति, अपि तु तदपेक्षया अन्य एव भवति। अन्य कः इत्युक्ते यस्य अवश्यम् इदानीम् उपदेशः आवश्यकः प्रकरणानुसारेण स एव इति। एवञ्च साक्षात् सूत्रकारेण उक्ता युक्तिः कुत्र पर्यवस्यति इत्युक्ते प्राणो न, कुतः प्राणाद् अध्युपदेशात्, प्राणादधि खलु अयम् उपदेशः वर्तते। प्राणस्य उपदेशानन्तरं खलु अयम् उपदेशः वर्तते। तर्हि प्राणो न, प्राणापेक्षया विलक्षण एव पदार्थः अत्र उपदिश्यते। तस्मात् प्राणो न, सदैव सत्यं तदेव समीचीनं, तदेव प्राणं परित्यज्यैव, भवता उक्तं प्राणम् अपरित्यज्य तथा न, प्राणं परित्यज्यैव अयम् उपदेशः प्रवर्तमानः अस्ति दृश्यते इति। तदेव किम् अपरित्यागः निरूपणीयः। प्राणं परित्यज्यैव अयम् उपदेशः, परित्यज्य वा अपरित्यज्य वा इति अस्माभिः इतः परं चिन्तनीयमस्ति। परन्तु सिद्धान्तिना प्रतिज्ञा क्रियते प्राणस्य उपासनम् अत्र उक्तं सत्यम् अङ्गीकरोमि, परन्तु तत् परित्यज्य अग्रे वस्त्वन्तरस्य उपदेशः कृतो वर्तते, स एव भूमा परमात्मा एव सः इति वक्तव्यम्। एवं वक्तव्ये प्राणादध्युपदेशात् इति सूत्रं कर्तव्यमासीत्। सम्प्रसादात् इति किमर्थम् उक्तम् इत्युक्ते सम्प्रसादशब्दः यदा प्रयुज्यते झटिति उपनिषत् सन्दर्भस्य स्मरणं येषां वर्तते तेषां बृहदारण्यके मनः गच्छति। तत्र सम्प्रसादः इति सुषुप्त्यवस्था उच्यते। तर्हि सुषुप्त्यवस्थां नीत्वा अयं पूर्वपक्षः योजनीयः। पूर्वपक्षे सुषुप्त्यवस्थां नीत्वा खलु पूर्वपक्षिणा तन्मतं समर्थितम्। अतः तत्सूचनाय अयं शब्दः प्रयुज्यते इति। सम्प्रसाद इति सुषुप्तं स्थानमुच्यते, सम्यक् प्रसीदत्यस्मिन् इति निर्वचनात्। बृहदारण्यके च स्वप्नजागरितस्थानाभ्यां सह पाठात्। बृहदारण्यके स्वप्नजागरितस्थानाभ्याम् अयं शब्दः पठितः सम्प्रसादः इति। तर्हि स्वप्नं जागृत सम्प्रसादः इत्युक्ते सुषुप्ति इति ज्ञायते खलु। एवं तस्याञ्च सम्प्रसादावस्थायां प्राणो जागर्ति इति प्राणः अत्र सम्प्रसादः अभिधीयते अभिप्रेयते। सम्प्रसादशब्देन साक्षात् सुषुप्त्यवस्था उच्यते। प्रकृते तु सम्प्रसादावस्थायां यः जागर्ति सः कार्यं करोति, कः प्राणः, सः अत्र सम्प्रसादः उच्यते लक्षणया। प्राणादूर्ध्वं भूम्नः उपदिश्यमानत्वात् इति सूत्रार्थः। प्राणादूर्ध्वम् उपदिश्यमानत्वात् अयं प्राणो न भवति भूमा। प्राण एव चेत् भूमा स्यात्, स एव तस्मादूर्ध्वम् उपदिश्येत इति अश्लिष्टमेव एतत् स्यात्। अश्लिष्टम् अयुक्तमेव एतत् स्यात्। यदि प्राण एव भूमा न भवति, स एव ततः परम् एकवारम् उपदिष्टश्चेत् पर्याप्तं। ततः ऊर्ध्वं तं परित्यज्यापि स एव उपदिश्यते इति न वक्तुं शक्यते। न हि नामैव नाम्नो भूयः इति। प्राणापेक्षया किञ्चित् उत्कृष्टम् उपदेष्टव्यं खलु। प्राणापेक्षया किम् उत्कृष्टं, प्राण एव उत्कृष्टः इति वक्तुं न शक्यते। नामापेक्षया नामैव उत्कृष्टम् इति वक्तुं न शक्यते। एवञ्च एतत् निरूपित उत्कृष्टत्वविशिष्टः कश्चित् पदार्थः वक्तव्यः।
सः स एव न भवति इति किं तर्हि नाम्नः अन्यदर्थान्तरम् उपदिष्टं वागाख्यं नामापेक्षया भूयः किम् इति पृष्टे नामापेक्षया अर्थान्तरमेव खलु उक्तम् अन्यः पदार्थः उक्तः वाग्वा नाम्नो भूयसी इति तथा वागादिभ्यो अपि प्राणादर्थान्तरमेव आप्राणात् वागादिभ्यः अपि आप्राणात् अर्थान्तरमेव तत्र ऊर्ध्वम् उपदिष्टं प्राणः इति पर्यन्तं ऊर्ध्वम् उपदिश्यमानमस्ति तर्हि ततः ऊर्ध्वं तदपेक्षया उत्कृष्टं किञ्चित् उपदिष्टं ततः ऊर्ध्वं तस्यापेक्षया उत्कृष्टं किञ्चित् उपदिष्टम् एवञ्च उत्कृष्टस्य उपदेशपरम्परा इयं प्रवर्तमाना अस्ति परित्यज्य अन्यदुपदिश्यते अयं क्रमः आरम्भात् दृश्यते एवं तर्हि सत्यं तर्हि अन्ते अततो गत्वा यद् उपदिश्यते तद् पूर्वं यद् उपदिष्टं तदपेक्षया अन्यदेव इति तद्वत् प्राणादूर्ध्वम् उपदिश्यमानः भूमा प्राणादर्थान्तरभूतो भवितुमर्हति जातम् अवस्थाविशेषं स्वीकृत्य एकस्यैव प्राणः जाग्रत् स्वप्नावस्थायां पूर्वं निरूपणम् एवं सुषुप्त्यवस्थागतस्य प्राणस्य भूम्नत्वम् इति भूमत्वं सुषुप्त्यवस्थागतस्य प्राणस्य भूमत्वम् इत्यपि नापेक्षते एकस्यैव प्राणः एकस्यैव प्राणस्य उत्कृष्टनिकृष्टभावः न सङ्गच्छते इत्युक्तं तथा वा एकस्यैव मास्तु नाम अवस्थां स्वीकृत्य सत्यम् एकस्यैव अवस्थाभेदेन उत्कर्ष अपकर्षभावः वक्तुं शक्यते खलु इत्युक्ते अगतिका कल्पना सा अगतिककल्पना तथा नापेक्षते खलु वस्त्वन्तरमेव विजातीयमेव वस्त्वन्तरम् उपदिष्टम् इति यदा वक्तुं शक्यते तदा अगतिककल्पनां नापेक्षते इत्येव अगत्या तथैव कल्पनीयं पूर्वपक्षिणा एवम् उच्येत वक्तुं शक्येत इदानीं पूर्वपक्षी पृच्छति भोः अत्र प्राणापेक्षया उपरि उपदिष्टं भूमतत्त्वं चेत् वयम् अङ्गीकुर्मः परन्तु उपरि उपदिष्टम् इत्येव इदानीं स्वरूपासिद्धिरस्ति प्राण एव तस्यैव विस्तारः अयम् इत्येव खलु लभ्यते प्राणः उपदिष्टः अनन्तरं भूयः इति प्रश्नः नास्ति नन्विह नास्ति प्रश्नः अस्ति भगवः प्राणात् भूयः इति सः न पृष्टवान् नापि प्रतिवचनमस्ति प्राणाद् वाव भूयः अस्ति इति तदपि नोक्तं शिष्योपि न पृष्टवान् गुरुरपि नोक्तवान् इति कथं प्राणादधि भूमा उपदिश्यते इत्युच्यते प्राणादधि उपदिश्यते वा प्राण एव प्रकारान्तरेण वर्ण्यते वा इति कथं भवता निर्णीतम् इति तर्हि प्राणविषयमेव च अतिवादित्वम् उत्तरत्र अनुकृष्यमाणं पश्यामः तदपि प्राणम् उक्त्वा प्राणविषयं नाम प्राणोपासकविषयं यः प्राणोपासनं करोति सः अतिवादी भवति अतिवाद्यसि अतीत्य वदति सर्वम् अतीत्य वदति समर्थो भवति इति तादृशं सामर्थ्यं तम् अतीत्य कोऽपि न वक्तुं शक्नोति इति प्राणविषयमेव च अतिवादित्वम् उत्तरत्र अनुकृष्यमाणं पश्यामः एष तु वा अतिवदति यः सत्येन अतिवदति इति एषः इत्युक्ते यः प्राणोपासकः सः अतिवदति इति उच्यते तस्मात् नास्ति प्राणात् अध्युपदेशः इति अत्रोच्यते न तावत् प्राणविषयस्यैव अतिवादित्वस्य एतत् अनुकर्षणमिति वक्तुं शक्यं विशेषवादात् यः सत्येन अतिवदति इति पश्यतु अत्र अतिवादित्वम् उक्तं परन्तु प्राणोपासकस्य अतिवादित्वम् उक्तम् इति भवता भ्रमो न कर्तव्यः इदं प्राणोपासकस्य अतिवादित्वं नोक्तं कुतः प्राणेन अतिवदति इति नोक्तं खलु सत्येन अतिवदति इति उक्तं सत्येन अतिवदति इति खलु उक्तं प्राणेन अतिवदति इति नोक्तं किमस्ति एष तु वा अतिवदति यः प्राणेन अतिवदति इति नोक्तं सत्येन अतिवदति इति उक्तं तर्हि प्राणोपासकस्य अतिवादित्वम् उक्तम् इति कथं भवता निर्णीयते इति
अत्र विशेषः अस्ति इति उक्तं। तदानीं पूर्वपक्षी वदति ननु विशेषवादोऽप्ययं प्राणविषये एव भविष्यति। अयं यः भवता उक्तः सः विशेषवादः अस्तु, सत्येनाति वदति, सत्यमादाय वदति, सर्वं भवतु, तदपि प्राणोपासकस्य विशेषः इति वयं वदामः इति पुनः पूर्वपक्षी पृच्छति। कथम् इत्युक्ते यथा एषः अग्निहोत्री यः सत्यं वदति इत्युक्ते एषः अग्निहोत्री यः सत्यं वदति, यः सत्यं वदति सः अग्निहोत्री एकं परिचायकम् उच्यते मन्यतां लोके। यथा एषः अग्निहोत्री यः सत्यं वदति इत्युक्ते न सत्यवदनेन अग्निहोत्रित्वं, केन तर्हि अग्निहोत्रेणैव। अयं कथम् अग्निहोत्री, यतः सत्यं वदति अतः अग्निहोत्री इति वा? सः अग्निहोत्री भवति, सत्यञ्च वदति, भवतु। अग्निहोत्री कथम्, अग्निहोत्रं करोति इति कृत्वा एव खलु अग्निहोत्री, सत्यं वदति इति कृत्वा अग्निहोत्री न। एवञ्च सत्यं वदति इति तु अग्निहोत्रित्वे प्रयोजकं न, अग्निहोत्रमेव अग्निहोत्रित्वे प्रयोजकम् इतिवत् केन तर्हि अग्निहोत्रेणैव अग्निहोत्रित्वं, सत्यवदनं तु अग्निहोत्रिणः विशेषः, अयं कश्चन विशेषः तस्य वर्तते इत्येव तात्पर्यं स्यात्। हो अयम् अग्निहोत्री अस्ति खलु अतः सत्यं वदति इत्युक्ते तस्य स्तुत्यर्थं सः अनृतं न वदेत्, अग्निहोत्री महान् अग्निहोत्री अस्ति सत्यं वदति इत्युक्ते एवं वक्तुः कः आशयः स्यात्, अयम् अग्निहोत्री शिष्टाचारवान् अतः सत्यकथनमपि तस्य भवति इति उक्त्वा तस्य अयं विशेषो वर्तते इति कथने खलु तात्पर्यं स्यात्। अग्निहोत्रित्वं सत्यवदनेन इति आयाति वा? न आयाति। तद्वदेव अग्निहोत्रिणः विशेषः तद् अन्येषामपि अस्ति, दर्शपूर्णमासादि याजिनामपि अस्ति सत्यं। आहिताग्नेः एव अस्ति आहिताग्नेरेव अस्ति। अस्तु तर्हि तत्र तं व्रतं परिपालयति इति अयं तस्य कश्चित् विशेषः इति खलु लभ्यते। तथा एष तु वा अतिवदति यः सत्येन अतिवदति इत्युक्ते न सत्यवदनेन अतिवादित्वं केन तर्हि प्रकृतेन प्राणविज्ञानेनैव। एष तु वा अतिवदति, कथम् एकम् अग्निहोत्रिणं प्रदर्श्य एष तु वा अग्निहोत्री यः सत्यं वदति इत्युक्ते अग्निहोत्रिणः अग्निहोत्रित्वं कथम्, अग्निहोत्रेणैव खलु। तद्वत् प्राणोपासकं प्रदर्श्य एष तु वा अतिवदति इत्युक्ते तस्य अतिवादित्वं प्राणविज्ञानेनैव इति लभ्यते। तं प्रदर्श्य तस्य असाधारणधर्मकः प्राणविज्ञानं तम् आदाय सः अतिवदति इति अतिवादित्वं प्राणविज्ञानप्रयुक्तम् इति लभ्यते इति उक्तम्। सत्येन अतिवदति इति सत्येन अतिवदति कश्चन विशेषः, सः अतिवदति सत्यमादाय यदि अतिवदति इत्यस्तु, सत्यम् आदाय सः अतिवादित्वं प्राप्नोति। कथं, प्राणविज्ञानवान् यतः अयं प्राणविज्ञानवान् तस्य महिमा वर्तते। कः महिमा? अतिवदति जातम्। अतिवादित्वं कथं तस्य? प्राणविज्ञानकृतविशेषेण अतिवादित्वं प्राप्तम्। इतोपि कश्चित् विशेषः, अतिवादित्वम् अनृतमादाय अपि सम्भवति, न अयं सत्यमादाय अतिवदति इति योजितं खलु। इदानीम् अयं सत्यमादाय अतिवदति इति अयमपि अस्यैव विशेषः। एवञ्च अतिवादित्वं तु प्राणविज्ञानकृतं प्राप्तं, तद् द्वेधा लोके प्रसिद्धम्। अयम् इतोपि कश्चित् विशेषः अस्य वर्तते, किं सत्यमादाय अतिवदति इति। तस्मात् किं जातम् इदानीं, प्राणोपासनस्यैव अनुवृत्ति, प्राणस्यैव अनुवृत्ति, परमात्मा न आगतः मध्ये इति। एष तु वा अतिवदति यः सत्येन अतिवदति इत्युक्ते न सत्यवदनेन अतिवादित्वं केन तर्हि प्रकृतेन प्राणविज्ञानेनैव इति भाष्यकारैः योजितं। सत्यवदनं तु प्राणविदो विशेषः इति। सत्यवदनं सत्यमादाय अतिवदति इति तु तस्य इतोपि कश्चित् विशेषः इत्येव लभ्यते। विशेष इति विशेषो विवक्ष्यते इति चेत् नेति ब्रूमः, खण्डनं।
नेति ब्रूमः श्रुत्यर्थपरित्यागप्रसङ्गः श्रुतेः अर्थः इत्युक्ते अत्र श्रुतेरर्थः नाम मुख्यार्थः मुख्यार्थः परित्यक्तः स्यात् एवं यदि भवता नीयते तर्हि मुख्यार्थः परित्यक्तः स्यात् कथम् इत्युक्ते श्रुत्या ह्यत्र सत्यवदनेन अतिवादित्वं प्रतीयते इति एष तु वा अतिवदति यः सत्येन अतिवदति इत्युक्ते भवदीययोजनं सम्यक् न कुतः सत्येन अतिवदति इत्युक्ते तत्र प्रयोज्यत्वं तृतीयार्थः प्रतीयते तर्हि सत्यवशात् अयम् अतिवादी भवति एष तु वा अतिवदति एषः इत्युक्ते सिद्धान्तरीत्या वक्ष्यमाणः एतावत्पर्यन्तम् उक्तः न एष खलु अतिवदति यः सत्येन अतिवदति तर्हि इतः पूर्वं यः प्रकृतः सः न अतिवदति कथं ज्ञायते तुशब्देन तस्य व्यावृत्तिः कृता प्राणविज्ञानवान् न अतिवदति प्राणविज्ञानवान् केवलं प्राणविज्ञानवान् एव तस्य अन्यत् किञ्चित् फलं स्यात् कः तर्हि अतिवदति सर्वान् अतीत्य कः वदति इत्युक्ते परमात्मज्ञानी एव वदति इति अभिप्रायेण तुशब्देन पूर्वप्रकृतं निराकृत्य अत्र तुशब्दस्य उपयोगः अस्ति पूर्वप्रकृतं निराकृत्य पूर्वप्रकृते पूर्वं यः प्रकृतः सः न अतिवदति एष तु वा अतिवदति एषः वक्ष्यमाणः खलु अतिवदति कुतः सः अतिवदति सत्येन अतिवदति कुतः सः अतिवादी इत्युक्ते सत्येन इति एष तु वा अतिवदति इति श्रुत्वा केन अतिवदति किं प्रयुक्तं तस्य अतिवादित्वम् इति आकाङ्क्षायां सत्येन इति तृतीया वर्तते तर्हि सत्यं सत्यमेव सत्यत्वं सत्यम् इत्येव सत्यत्वं मास्तु सत्यमेव अतिवादित्वे प्रयोजकं सत्यशब्दः परमात्मपरः परमात्मा एव अतिवादित्वे प्रयोजकः इति आयाति परमात्मविज्ञानम् इति वा पर्यवस्यति तावदेव सत्यवदनं तु नेति ब्रूमः श्रुत्यर्थपरित्यागप्रसङ्गात् श्रुत्या ह्यत्र सत्यवदनेन अतिवादित्वं प्रतीयते यः सत्येन अतिवदति सोऽतिवदति इति नात्र प्राणविज्ञानस्य संकीर्तनमस्ति पश्यन्तु प्राणविज्ञानम् अत्र नास्ति एष तु वा अतिवदति यः सत्येन अतिवदति इत्यत्र प्राणविज्ञानवान् इति तु शब्देन नोक्तं खलु तर्हि अतिवादित्वे प्रयोजकं किम् इत्यपेक्षायां प्राणविज्ञानं प्रयोजकं वा सत्यं प्रयोजकं वा इत्युक्ते प्राणविज्ञानं प्रयोजकम् इति तु शब्दमर्यादया न लभ्यते सत्यं प्रयोजकम् इति तु शब्दमर्यादया लभ्यते सत्येन इति तृतीयान्तस्य पदस्य सत्वात् भवता किं चिन्तितं प्राणविज्ञानं पूर्वमुपस्थितम् इति तत् प्रकरणात् तु प्राणविज्ञानं सम्बध्येत प्राणविज्ञानं यदि योजनीयं तर्हि प्रकरणवशात् इति वक्तव्यं तत्र प्रकरणानुरोधेन श्रुतिः परित्यक्ता स्यात् तर्हि प्रकरणं दुर्बलं प्रकरणं नाम सन्निधिः इदानीं तत् दुर्बलः खलु श्रुतिः वाचकशब्दः वर्तते चेत् तदेव खलु आदर्तव्यं प्रकृतव्यावृत्त्यर्थश्च तुशब्दो न सङ्गच्छेत तदपि मया उक्तं किल प्रकृतव्यावर्तकः तुशब्दः तु इत्यनेन प्रकृतस्य व्यावृत्तिः क्रियते एष तु अतिवदति इत्युक्ते एतावत्पर्यन्तं यः उक्तः न तदपेक्षया विलक्षणः तुशब्देन पूर्वस्य व्यावृत्तिः क्रियते एष तु वा अतिवदति इति सत्यं त्वेव विजिज्ञासितव्यम् इति च सत्यं त्वेव एतावत्पर्यन्तं यदुक्तं तन्न सत्यं तु खलु सत्यं खलु मया विजिज्ञासितव्यम् इत्युक्ते एतावत्पर्यन्तं यदुक्तं तदनृतम् इति लभ्यते सत्यं त्वेव विजिज्ञासितव्यम् इति च प्रयत्नान्तरकरणम् अर्थान्तरविवक्षां सूचयति सत्यं त्वेव खलु विजिज्ञासितव्यम् इति प्रयत्नान्तरकरणं तर्हि एतावत्पर्यन्तं यद्यद् उपस्थापितं तत् सत्यं न सत्यं विजिज्ञासितव्यम् इति इतः परं कश्चन प्रयत्नेन विषयान्तरं प्रविशामः इति प्रतीयते तस्मात् यथा एकवेदप्रशंसायां प्रकृतायाम् एष तु महाब्राह्मणो यश्चतुरो वेदान् अधीते इत्येकवेदेभ्यो अर्थान्तरभूतश्चतुर्वेदः प्रशस्यते तादृगेतद् द्रष्टव्यं लौकिकमुदाहरणं दीयते तत्र एकवेदप्रशंसा इत्युक्ते एकवेदज्ञः कश्चिदस्ति तस्य प्रशंसा प्रसक्ता एतावत्पर्यन्तं तस्य प्रशंसा कृता इतः परं
एष तु वा महाब्राह्मणः यः चतुरो वेदान् अधीते इति वदितं द्रष्टव्यम्। इदानीम् एकं वेदं यः जानाति एष तम् उपस्थाप्य एष तु इत्यनेन अन्यान् तेभ्यः इमं व्यावर्त्य एष तु वा महाब्राह्मणो चतुरो वेदान् अधीते इत्येकवेदेभ्यः एकवेदविद्भ्यः अर्थान्तरभूतश्चतुर्वेदः चतुर्वेदवित् प्रशस्यते तादृगेतद् द्रष्टव्यं। न च रूपयैव विवक्षया भवितव्यम् इति नियमोऽस्ति। किमुच्यते? पूर्वपक्षिणा पृष्टमासीत् भूयप्रश्नप्रतिवचनपरम्परा अत्र नास्ति, तत्र समाप्ता दृश्यते खलु। सत्यं समाप्ता, परन्तु भूयः प्रश्नं कृत्वा एव उत्तरं वक्तव्यम् इति नास्ति कोऽपि नियमः। नास्ति, भूयो विषयकं प्रश्नं कृत्वा एव उत्तरं वक्तव्यमिति नास्ति। न च प्रश्नप्रतिवचनरूपया एव अर्थान्तरविवक्षया इत्युक्ते अर्थान्तरविवक्षा यत्र अस्ति तत्र प्रश्नप्रतिवचनक्रमः अपेक्षते इति कोऽपि नियमो नास्ति। एवं नियमो नास्ति। प्रकृतसम्बन्ध असम्भवकारित्वात् अर्थान्तरविवक्षायाः असम्भवकारितत्वात् अर्थान्तरविवक्षायाः। पश्यतु, अर्थान्तरं विवक्षितं वा अथवा प्रकृत एव अर्थः अनुवर्तते वा इति कथं निर्णेतव्यम् इत्युक्ते यदि पूर्वोक्तेन सम्बन्धो नास्ति तर्हि इदम् अर्थान्तरम् इति लोके निर्णीयते। तत्र प्रश्नप्रतिवचनादिकमस्ति वा इति नियमो नास्ति, क्वचित् स्यात् क्वचित् न स्यात्। तत्र गुरुशिष्यसंवादरूपेण आख्यायिका एतावत्पर्यन्तं प्रवृत्ता, एतावत्पर्यन्तं प्रश्नप्रतिवचनपरम्परा दृष्टा इति कृत्वा पूर्वपक्षिणा तथा चिन्त्यते। सम्यगेव अस्ति, परन्तु तथा कोऽपि नियमो नास्ति इति वदति। किं कारणमिति चेत् पश्यन्तु, तत्र प्राणान्तम् अनुशासनं श्रुत्वा तूष्णीभूतं नारदं स्वयमेव सनत्कुमारो व्युत्पादयति। एवमपि गुरुशिष्यसंवादस्थले लोकेपि दृश्यते। कदाचित् शिष्यः उपरि न पृच्छति इति मन्यतां, तदा गुरुः स्वयमेव त्वया न पृष्टं, वस्तुगत्या एवं वक्तव्यं वक्तुं शक्नोति खलु। सः न पृच्छति, मया किमर्थं वक्तव्यम् इति न। वस्तुगत्या एतदुपरि किञ्चित् वक्तव्यमस्ति, सः पृच्छेत्, न पृच्छति इति मन्यतां, न पृच्छति न वक्तव्यम् इति तु न गुरुः न तूष्णीं भवति। एवं प्रष्टव्यं, त्वया न पृष्टं, अतः एतदुपरि किञ्चिदस्ति इति वास्तविकं समाधानम् अन्यदस्ति चेत् तद्वदत्येव इत्यपि दृश्यते लोके। तद्वदत्र स्थितिः। एवं योजनीयमिति। तत्र प्राणान्तम् अनुशासनं श्रुत्वा तूष्णीभूतं नारदं स्वयमेव सनत्कुमारो व्युत्पादयति इति स्वीक्रियतां। सनत्कुमारः स्वयमेव व्युत्पादयति। यत् प्राणविज्ञानेन विकार अनृतविषयेण अतिवादित्वम् अनतिवादित्वमेव वा तत् एष तु वा अतिवदति यः सत्येन अतिवदति इति। पश्यतु, प्राणविज्ञानेन यद् अतिवादित्वं तद् अतिवादित्वं न, किन्तु अनतिवादित्वमेव। प्राणविज्ञानेन अतिवादित्वम् इति न भ्रमितव्यं, तद् अतिवादित्वं न इति। यत् प्राणविज्ञानेन कुतः विकार अनृतविषयेण प्राणविज्ञानेन यद् अतिवादित्वं प्राप्तं तद् अतिवादित्वं न, कुतः असत्येन खलु एतत् सर्वम् असत्यम् आदाय यः अतिवदति इदं न मुख्यम् अतिवादित्वं। यः सत्येन अतिवदति स एव वस्तुगत्या अतिवादी इति विवक्षा वर्तते इति। एष तु वा अतिवदति यः सत्येन अतिवदति इति। तत्र सत्यम् इति परं ब्रह्मोच्यते। कथं ज्ञायते? परमार्थरूपत्वात् सत्यं ज्ञानमनन्तं ब्रह्म इति च श्रुत्यन्तरा इति। तथा व्युत्पादिताय नारदाय सोऽहं भगवः सत्येनातिवदानि इत्येवं प्रवृत्ताय विज्ञानादि। तर्हि नारदः इदानीं चिन्तयति, सत्येन अतिवदति स एव अतिवादी वा, तर्हि अहं तथा इच्छामि, किं मया कर्तव्यं?
यदि सत्यप्रयुक्तम् अतिवादित्वं मम अपेक्षते तर्हि किं करवाणि इत्येवं जिज्ञासया प्रवृत्ताय विज्ञानादिसाधनपरम्परया भूमानम् उपदिशति। विज्ञानादिसाधनपरम्परया श्रवणमननादिपरम्परया इति मध्ये विद्यमानानि वाक्यानि तत्परतया योजनीयानि इति उच्यते। मध्ये इतोपि कानिचित् वाक्यानि सन्ति, तत्र आत्मज्ञानसाधनानि उपदिश्यन्ते, श्रवणमननादीनि उपदिश्यन्ते, एवं योजनीयं प्रकरणम् इति अभिप्रायः। विज्ञानादिसाधनपरम्परया भूमानम् उपदिशति। तत्र यत् प्राणात् अधि सत्यं वक्तव्यं प्रतिज्ञातं तदेव इह भूमेत्युच्यते इति गम्यते। एवं विचार्यमाणे यत् प्राणात् अधि वक्तव्यं, प्राणापेक्षया अवश्यं किञ्चित् अधि उपरि वक्तव्यमस्ति, तच्च प्रतिज्ञातम् उपक्रमे, तदेव इह इदानीं भूमा इति परमात्मा उच्यते इति गम्यते। तस्मात् अस्ति प्राणादधि भूम्नः उपदेशः इत्यतः प्राणादन्यः परमात्मा भूमा भवितुमर्हति। एवञ्च इह आत्मविविदिषया प्रकरणस्य उत्थानम् उपपन्नं भविष्यति। आत्मविविदिषया खलु प्रकरणम् उपक्रान्तं, तदपि उपपन्नं भविष्यति। प्राण एव इह आत्मा विवक्षितः इत्येतदपि नोपपद्यते। पूर्वपक्षिणा उक्तं प्राण एव आत्मा उपक्रमे वर्तते इति पूर्वपक्षिणा यदुक्तं तदसत्। कुतः न हि प्राणस्य मुख्यया वृत्त्या आत्मत्वमस्ति। चेतनपरः आत्मशब्दश्चेदपि न शक्यते, स्वरूपपरश्चेदपि न शक्यते, केवलं यौगिकार्थमादाय शक्यते, तदपि मुख्यं न शक्यते। प्रायेण सः व्याप्तः इत्येव, सर्वव्याप्तो नास्ति। अतः मुख्यया वृत्त्या आत्मत्वं प्राणस्य नास्ति। न च अन्यत्र परमात्मज्ञानात् शोकनिवृत्तिरस्ति, नान्यः पन्था विद्यते अयनाय इति श्रुत्यन्तरात्। तं मा भगवान् शोकस्य परं तारयतु इति च उपक्रम्य उपसंहरति। तस्मै मृदितकषायाय तमसः पारं दर्शयति भगवान् सनत्कुमारः इति। अत्र आत्मज्ञानात् अतिरिक्तेन केनचित् उपायेन शोकनिवृत्तिर्न भवति इत्यपि उपनिषत्सु प्रसिद्धं। तर्हि तदेव अत्र अवगन्तव्यम्। अपि च तं मा भगवान् शोकस्य परं पारं तारयतु। मा इति माम् इत्यर्थे, तं मां मा तारयतु इति न, मां तारयतु। भगवान् शोकस्य परं पारं तारयतु इति च उपक्रम्य उपसंहरति। तस्मै मृदितकषायाय, मृदितः कषायः, कषायशब्देन कर्मवासना उच्यते। मृदितकषायाय यः नष्टवासनः तस्मै तमसः पारं दर्शयति भगवान् सनत्कुमारः इत्यपि श्रुतौ वर्तते। तमसः पारं, तमश्शब्देन अज्ञानम् उच्यते। तम इति शोकादिकारणम् अविद्या उच्यते। प्राणान्ते तर्हि किं भवति? अविद्यायाः पारं तारयति इत्युक्ते अविद्या अनधीनं वस्तु श्रावयति इत्युक्ते आत्मतत्त्वमेव तत्। अन्यत् सर्वं विकारजातम् अविद्यायाः परिणामः इति कृत्वा तमसः पारं दर्शयति इत्यनेनापि आत्मतत्त्वम् इह उपदिष्टं, परमात्मा उपदिष्टः इति ज्ञायते। प्राणान्ते च अनुशासने न प्राणस्य अन्यायत्तता उच्येत। यदि न प्राणस्य अन्यायत्तता उच्येत, पश्यतु, इदम् अनुशासनं प्राणान्तम् इति यदि स्वीक्रियते, अत्रत्यम् अस्मिन् प्रकरणे कृतम् अनुशासनं प्राणान्तं, प्राणापेक्षया उपरि किमपि नोपदिष्टम् इत्युच्येत यदि, तर्हि प्राणः स्वतन्त्रः इति उच्येत। परन्तु तथा नास्ति। प्राणः अन्याधीनः इति अत्र उच्यते। आत्मनः प्राणः इति च ब्राह्मणम्, अत्रैव आत्मतः प्राणः इति वा? आत्मतः इत्येव स्यात्, मुद्रणदोषः अस्ति। आत्मतः न, श्रुतौ वाक्यं किमस्ति द्रष्टव्यं खलु, स्वकीयपदं न, श्रुतौ विद्यमानं पदं। तर्हि तस्य सकाशात् उत्पन्नः अयमिति श्राव्यते, तस्मात् अन्याधीनः। प्रकरणान्ते च परमात्मविवक्षा भविष्यति। भूमा तु प्राण एव इति चेत् न। इदानीं पुनः एका शङ्का। प्रकरणान्ते च परमात्मविवक्षा भविष्यति, भूमा तु प्राण एव इति चेत् शङ्का अवगता वा? तथा न, तज्जातं
तज्जातम्। अन्या शङ्का प्रकरणस्य अन्ते अत्र पश्यन्तु प्रकरणस्य उपक्रमे आत्मतत्त्वं पृष्टम् अनेन तर्हि आत्मतत्त्वम् उपदेष्टव्यं सत्यम् आत्मतत्त्वम् उपदेष्टव्यमेव उपदिष्टञ्च वर्तते परन्तु कुत्र प्रकरणस्य अन्ते भूमा इति शब्देन परमात्मा नोपदिश्यते इत्यस्तु प्रकरणस्य अन्ते आत्मतत्त्वम् उपदिष्टम् इति स्वीक्रियतां भूमा तु प्राण एव इति स्वीक्रियताम् इति एवं शङ्का प्रकरणान्ते च परमात्मविवक्षा भविष्यति भूमा तु प्राण एव इति चेत् न स भगवः कस्मिन् प्रतिष्ठित इति स्वे महिम्नि इत्यादिना भूम्नः एव आप्रकरणसमाप्तेरनुकर्षणात् अयं भूमा यदा उपदिष्टः इतः परं सः न त्यक्तः यदि प्रकरण भूमा प्राणः परमात्मा अन्ते उपदिश्यते इत्युक्ते भूमानं त्यक्त्वा खलु परमात्मा उपदेष्टव्यः परन्तु तथा न दृश्यते भूमा यदा उपदिष्टः इतः परं सः कदापि न त्यक्तः सः एवं मध्ये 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 आगच्छति अतः प्रकरणपरिसमाप्तिपर्यन्तं सः भगवः कस्मिन् प्रतिष्ठते इति स्वे महिम्नि इत्यादिना भूम्न एव आप्रकरणसमाप्तेरनुकर्षणात् एतत् अधिकरणं पठित्वा पुनः एकवारं प्रकरणं दृष्ट्वा मनसि एवं धर्तव्यं तर्हि अधिकरणम् एवं वक्तुं शक्यते काः युक्तयः सन्ति इति स्मर्तव्यं वाक्यानि स्मर्तव्यानि तर्हि कथं क्रमेण उपपादनीयमिति स्वयमेव आलोचयितुं शक्यते अतः इदं सम्यक् अवधार्य अधिकरणं सम्यक् अवधार्य पुनः प्रकरणम् एकवारं द्रष्टव्यम् एवमेव अस्ति वा इति वाक्यानि सन्ति वा इति तदा सम्यक् तिष्ठति स भगवः कस्मिन् प्रतिष्ठित इति स्वे महिम्नि इत्यादिना भूम्न एव आप्रकरणसमाप्तेरनुकर्षणात् वैपुल्यात्मिका च भूमरूपता सर्वकारणत्वात् परमात्मनः सुतरामुपपद्यते भूमरूपता वैपुल्यात्मिका तत् भूमशब्देन उच्यते सम्यक् परमात्मनि निरतिशयं वैपुल्यमस्ति अपरिच्छिन्नत्वात् अतः तस्य सुतराम् उपपद्यते धर्मोपपत्तेश्च अपि च ये भूम्नि श्रूयन्ते धर्माः परमात्मन्युपपद्यन्ते यत्र नान्यत् पश्यति नान्यत् शृणोति नान्यत् विजानाति स भूमा इति दर्शनादिव्यवहाराभावं भूमनि अवगमयति परमात्मनि च अयं दर्शनादिव्यवहाराभावः अवगतः अन्यत्र अवगतः यत्र त्वस्य सर्वमात्मैवाभूत् तत् केन कं पश्येत् इत्यादि श्रुत्यन्तरात् योऽप्यसौ सुषुप्त्यवस्थायां दर्शनादिव्यवहाराभावः उक्तः सुषुप्त्यवस्थायाम् अस्ति खलु प्राणस्यापि इति पूर्वपक्षिणा उक्तं सः अपि आत्मनैव असङ्गत्वविवक्षया उक्तः न प्राणस्वभावविवक्षया पश्यतु सुषुप्त्यवस्थायां सर्वव्यवहारशून्यता कुतः आत्मनः असङ्गत्वात् तत्र कोऽपि विक्षेपो नास्ति इति कृत्वा व्यवहाराभावः तदपि आत्मनः असङ्गत्वादेव सुषुप्त्यवस्था अपि तादृशी सुषुप्त्यवस्था कुतः व्यवहारशून्या इत्युक्ते सुषुप्त्यवस्थायां केवलं भासमानः आत्मा असङ्गः अत एव इति अत एव तस्मात् तदपि प्राणस्य महिमा न इति प्राणस्वभावविवक्षया न परमात्मप्रकरणात् यदपि तस्याम् अवस्थायां सुखमुक्तं सुषुप्त्यवस्थायां सुखमुक्तं तदप्यात्मनैव सुखरूपत्वविवक्षया सुषुप्त्यवस्थायां व्यवहारलोपो वा सुखानुभवो वा सर्वं परमात्मनः स्वभावः यतः आह एषोऽस्य परम आनन्दो एतस्यैवानन्दस्य अन्यानि भूतानि मात्रामुपजीवन्ति इति इहापि यो वै भूमा तत्सुखं नाल्पे सुखमस्ति भूमैव सुखम् इति सामयसुखनिराकरणेन ब्रह्मैव सुखं भूमानं दर्शयति सामयसुखनिराकरणेन सामयं सुखं विषयसुखम् इत्यर्थः आमयसहितं माया न आमयः अमय पापं कालुष्यम् इत्यादि अर्थः एवं रोगः अपि उच्यते इत्युक्ते किञ्चित् दुष्टम् इत्यर्थः आमयः सामयं सुखम् आमयेन सहितं सुखं व्यावर्तयितुं सामयसुखनिराकरणेन ब्रह्मैव सुखं भूमानं दर्शयति
सामयसुखनिराकरणं कुत्र कृतं नाल्पे सुखमस्ति अल्पे इत्युक्ते विषयजन्यवृत्तौ सुखं नास्ति अल्पाल्पसुख अभिव्यक्त्यर्थं खलु विषयजन्यवृत्तिः सम्पाद्यते अनुकूलत्वेन प्रदीयमानेभ्यो विषयेभ्यो वृत्तिः सम्पाद्यते किमर्थम् इत्युक्ते ईषदीषद् आत्मस्वरूपसुख अभिव्यक्त्यर्थम् इदम् अल्पमेव भवति अल्पे सुखं नास्ति इति विषयजन्यवृत्तौ सुखत्वनिराकरणेन तदेव सामयसुखं नाम तदेव विषयजन्यवृत्तिः तत्र तस्य सुखत्वनिराकरणपूर्वकं किं करोति ब्रह्मैव सुखं भूमैव सुखम् इति दर्शयति विकाराणाम् अनृतत्वस्य आपेक्षिकत्वात् अमृतत्वस्य आपेक्षिकत्वात् अमृतत्वम् अपि प्राणे योजनं कृतं प्राणस्य अमृतत्वमस्ति इति परन्तु प्राणस्य अमृतत्वं मुख्यं न भवति लोकव्यवहार सिद्धं स्यात् स्तुतिरूपं वा वक्तव्यं स्यात् अतः परमकारणस्यैव मुख्यम् अमृतत्वम् इति परमात्मानं गमयति विकाराणाम् अमृतत्वस्य आपेक्षिकत्वात् अतोऽन्यदार्तम् इति च श्रुत्यन्तरात् विनाशी इत्यर्थः आर्तं विनाशी अतोऽन्यत् परमात्मनः सकाशात् अन्यत् सर्वं विनाशी इति श्रुत्यर्थः तथा च सत्यत्वं स्वमहिमप्रतिष्ठितत्वं सर्वगतत्वं सर्वात्मत्वम् इति च एते धर्माः श्रूयमाणाः परमात्मन्येव उपपद्यन्ते नान्यत्र धर्मोपपत्तेश्च इति सूत्रं तस्य व्याख्यानं तस्य अर्थः उच्यते इदानीं सत्यत्वं स्वमहिमप्रतिष्ठितत्वं सर्वगतत्वं सर्वात्मत्वम् इति च एते धर्माः श्रूयमाणाः परमात्मन्येव उपपद्यन्ते नान्यत्र तस्मात् भूमा परमात्मा इति सिद्धम् एवं तथैव अतएव उपपद्यन्ते इति उक्तं कथञ्चित् उपपत्तिर्न भवति सा अस्तु